तासीनान् आदरणीयान् अस्माकं जनपदस्य शिक्षणाधिकारिणः अस्माकं विद्यालयस्य प्रत्वार्या समस्ता गुरुः तथा प्रातरः भगिनश्च। मम नाम चावड़ा हार्दिक अस्ति। अहं संस्कृतसप्ताहावसरे यथामिति आधुनिककाले संस्कृतस्य महत्त्वमिति विषयोपरि वदामि। संस्कृतम् एकं प्राचीनतम भाषा अस्ति। यह न केवल भारतस्य सांस्कृतिक आधारशिला अपितु विश्वस्य अपि अमूल्यं धरोहर अस्ति। आधुनिककाले अपि संस्कृतभाषायाः महत्त्वं बहुधा वर्धमानम् अस्ति। तस्य विस्तृतं विवेचनम् अधस्तात् दीयते। वैज्ञानिकोक्तं भाषा संस्कृतम् एकम् अत्यन्तं नियमबद्धा स्पष्टा संरचिता भाषा अस्ति। नासा अपि अनेकेषु शोधेषु दर्शयति यत् संस्कृतं कम्प्यूटेशनल लिंग्विस्टिक्स कृते अतीव उपयुक्ता भाषा अस्ति। संस्कृतव्याकरणस्य सूत्रात्मकता पाणिनिना व्यवस्थितं यः मशीन लर्निंग वा AI ग्रामर प्रणालीना आदर्शम् अस्ति। संस्कृतं चिरकालिकी भाषा अस्ति। यूनेस्को द्वारा स्वीकृतं यत् संस्कृतम् अमर भाषा अस्ति। तस्य स्वरूपं न परिवर्तयते, अतीव संरक्षितं च अस्ति। आधुनिके यन्त्रयुगे अपि संस्कृतं न केवलं प्राचीनभाषा किन्तु संभाव्य भविष्यस्य वैज्ञानिक आध्यात्मिकं च आधारः अस्ति। संस्कृत पठित्वा न केवलं धर्मज्ञानं लभ्यते अपितु विज्ञान, तर्क, योग, साहित्य, मानसशास्त्र, नेतृत्वशक्ति च वर्धन्ते। संस्कृतं न मरणस्य भाषा किन्तु जीवनस्य अमूल्यम् अस्तु। जय हिंद।